श्री गुरुदेव दत्त। हरि ओम। यज्ञेन यज्ञमयजन्त देवा सानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानस्य छन्द यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसय्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान काम कामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं।